बस 1 मिनट में उसको थोड़ा सा लाइव हो गया सर। ओके। वागर्थावि संपृक्तो वागर्थ प्रतिपत्तये जगतः पितरो वंदे पार्वती परमेश्वरो। मैं डॉक्टर राजकुमार संस्कृत शौर्यम अनुसंधान संस्थान वाराणसी के तत्वाधान में नेशनल ई कॉन्फ्रेंस का आज 21वां दिन है, जिसका विषय है राष्ट्रीय शिक्षा नीति 2020 के संदर्भ में भारतीय ज्ञान परंपरा। आज हमारे बीच विशिष्ट वक्ता के रूप में डॉक्टर महेश कुमार पाणिग्राही, आप असिस्टेंट प्रोफेसर डिपार्टमेंट ऑफ एजुकेशन, सेंट्रल संस्कृत यूनिवर्सिटी दिल्ली, आप पूरी कैंपस से हैं। आपका विषय है भारतीय ज्ञान परंपरा या मूलम संस्कृतम। महोदय, आपका संस्कृत शौर्यम अनुसंधान संस्थान में संयोजक के रूप में मैं आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। इस कार्यक्रम के अध्यक्ष प्रोफेसर नीलाभ तिवारी गुरुजी, उनके तरफ से भी मैं आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। संस्कृत शौर्यम अनुसंधान संस्थान के जुड़े हुए सभी सदस्यों की तरफ से भी मैं आपका हार्दिक स्वागत एवं अभिनंदन करता हूं। एवं इस कार्यक्रम के जो जुड़े हुए हमारे श्रोता हैं, उनका भी मैं हार्दिक स्वागत एवं अभिनंदन करता हूं। आज हम लोग आप विशिष्ट वक्ता के रूप में थोड़ा जान लेते हैं परिचय के रूप में। सर के द्वारा 3 पुस्तकें एजुकेशन के क्षेत्र में प्रकाशित हुई हैं, जो बहुत अद्भुत हैं, जो आप पाठ्यक्रम में भी देखते हो चलते हैं। इसके साथ साथ हम बात करेंगे शोध पत्र की बात, जो शोध पत्र प्रकाशित हुए हैं, वो 29 शोध पत्र प्रकाशित हो चुके हैं। आप शोध पत्र की गुणवत्ता देखें तो बहुत उच्च स्तर पे आपके शोध पत्र रहते हैं, और आप जहां भी आपका शोध पत्र होता है, आपके शोध पत्र की हमेशा सराहना होती है। आपके शोध पत्र हमेशा उच्च कोटि के होते हैं। एवं वर्कशॉप सेमिनार की बात करें तो आपका 70 वर्कशॉप एवं सेमिनार हैं जो आपने प्रेजेंट किया है, और आप हर जहां भी सेमिनार होता है, आपको अधिकतर लोग आपके पेपर के, आपके प्रस्तुति से लोग हमेशा खुश रहते हैं। बच्चे भी आपके डिपार्टमेंट, पूरी कैंपस के जो बच्चे हैं जुड़े रहते हैं, वो भी बहुत काफी प्रभावित रहते हैं। तो आइए समय न लेकर के आइए हम लोग आज के विशिष्ट वक्ता सर के द्वारा सुनते हैं। धन्यवाद सर। आवाज सर नहीं आ रही है। हाँ, नमो नमः। शुभ संध्या। सर्वेभ्य श्रोतृभ्य स्वागतम सुस्वागतम। संस्कृत शौर्यम अनुसंधान संस्थानम रामनगर वाराणसी उत्तर प्रदेश तः या संस्था ई कॉन्फ्रेंस अत्र राष्ट्रीय स्तरे आयोजनं करोति। तदर्थं संस्थायाः कृते धन्यवादं स्वागतं व्याहरामि। पुनश्च अस्माकम् अत्र ये अध्यक्षाः सन्ति, भोपाल परिसरस्य आदरणीयाः प्रोफेसर नीलाभ तिवारी महोदयाः, तेभ्यः अपि अहं कार्तज्ञं विनिवेदयामि। अत्र अस्माकं संयोजकरूपेण डॉक्टर राजकुमार महोदयाः उपस्थिताः सन्ति, तेभ्यः अपि अहं स्वागतं सुस्वागतं व्याहरामि। वास्तविकरूपेण ज्ञानस्य प्रचारार्थं, ज्ञानस्य प्रसारार्थं, ज्ञानस्य अभिवर्धनार्थं गुप्तरूपेण सुप्तरूपेण वा स्थितानां तथ्यानां प्रकाशनार्थं ये निरन्तरं प्रयासमानाः सन्ति, तेभ्यः सर्वेभ्यः विद्वद्वरेण्येभ्यः अहम् अत्र ई कॉन्फ्रेंस पक्षतः श्रोतॄणां कृते स्वागतं धन्यवादं च विज्ञापयामि। मूलतः अद्य अस्माकं चर्चितः विषयः अस्ति भारतीय ज्ञानपरम्परायाः मूलं संस्कृतम्। मनसि आदौ जिज्ञासा आयाति यत् भारतीय ज्ञानपरम्परा इत्युक्ते किम्? पूर्वे तु नासीत्। अस्माकं जन्मनः आरभ्य
अध्ययनकाले एषः शब्दः प्रायशः लुप्तप्राय कोऽपि न वदति स्म। तत्र कदाचित् अश्रूयमाण अयं शब्दः। सम्प्रति परन्तु अस्मिन् विषये बहु चर्चा चलति। सर्वेपि विद्वांसः अस्मिन् उपरि कार्यं कुर्वन्ति। अत्र तर्हि भारतीय ज्ञानपरम्परा इत्यस्य कः अर्थः वा किम् उद्देश्यम्, एतस्य उत्थापनम् उपस्थापनं किमर्थम् अभवत्? यदि सामान्यतः चिन्तयामः, अस्माकं शिक्षाव्यवस्था या आसीत्, शिक्षाव्यवस्था सामान्यरूपेण चलति स्म। आयोगानां निर्माणं भवति, प्रतिवेदनाधारेण सामान्यरूपेण शिक्षाव्यवस्थायाः परिवर्तनम् आयाति, व्यवस्थायां परिवर्तनं कारयन्ति। पुनः समितीनां निर्माणं भवति, नीतीनां शिक्षानीतीनां निर्धारणं भवति। परन्तु वास्तविकरूपेण ये नीतयः पूर्वे प्रस्तुताः अभवन्, अथवा ये आयोगाः, याः नीतयः अथवा ये आयोगाः पूर्वे आसन्, तत्र केवलं सामान्यरूपेण पाश्चात्ये ये विषयाः सन्ति, तेषां विषयाणाम् उपस्थापनं कथं वा भारते भवितुमर्हति, तदर्थमेव प्रयासः। परन्तु प्राक्प्रथमरूपेण NEP 2020 मध्ये भारतीयतायाः उपरि बलं प्रदत्तमस्ति। भारते किम् अस्ति, भारते किम् आसीत्, भारतीयाः किम् इच्छन्ति, कथं वा केन रूपेण शिक्षाव्यवस्थां चालयामश्चेत् अस्माकं भारतीयानां ज्ञानस्य अभिवृद्धि भारतीयवत् भवितुमर्हति, तदर्थम् अत्र राष्ट्रियशिक्षानीतौ 2020 मध्ये उल्लेखः वर्तते। ततः एव अस्माकं भारतीयज्ञानपरम्परा इति शब्दः आगतः। तदुपरि अपि अस्माकं शिक्षणसंस्थासु विभागोऽपि पृथक् रूपेण उद्घाटितः अभवत् एवं कार्यमपि चलति। तर्हि NEP 2020 विषये सामान्यं ज्ञात्वा वयम् अग्रे सराम यत् एतस्य कः संस्कृत अथवा भारतीय ज्ञानपरम्परा मध्ये किं किम् अस्ति इति। अद्य सर्वादौ राष्ट्रियशिक्षानीतिविषये किञ्चित् सामान्यं जानीमः। ततः परं राष्ट्रियशिक्षानीतौ भाषाविषयकविचारः, पुनः भारतीयज्ञानपरम्परा एवं भारतीयज्ञानपरम्परायाः मूलं संस्कृतम् इति एतेषु विषयेषु विचारं कुर्मः। यदि राष्ट्रियशिक्षानीतिविषये चिन्तयामः तर्हि प्रथमे प्रारूपसमितिमध्ये 4 सदस्याः आसन्। अर्थात् निर्माणात् प्राक् राष्ट्रियशिक्षानीतेः स्वरूपं कथं भवितुमर्हति वा स्वरूपं कथं भवेत् इति विचारयितुं 4 सदस्याः आसन्। एवं के कस्तूरिरङ्गन् महोदयानाम् आध्यक्षे एव राष्ट्रियशिक्षानीति निर्मिता अभवत्, यत्र अस्माकं 7 सदस्याः, एकः सचिवः कार्यरतः आसन्। राष्ट्रियशिक्षानीतेः स्वरूपमपि किञ्चित् भिन्नरूपेण। तत्र 4 भागाः सन्ति। प्रथमभागः विद्यालयीयशिक्षा, द्वितीयभागः उच्चशिक्षा, तृतीयभागः अन्यानि मुख्यानि दृष्टिपातनीयानि क्षेत्राणि एवं चतुर्थभागः क्रियान्वयनस्य नीतिः। प्रत्येकस्मिन् भागे अपि केचन अध्यायाः सन्ति। यथा प्रथमभागे 8 अध्यायाः, द्वितीयभागे 11 अध्यायाः, तृतीयभागे 5 अध्यायाः एवं च चतुर्थभागे 3 अध्यायाः सन्ति। एवं प्रारूपम् अस्माकं राष्ट्रियशिक्षानीतेः 2020 इत्यस्य वर्तते। यदि सम्पूर्णरूपेण नीतिं विचारयामः वा विश्लेषणं कुर्मः तर्हि नीतेः दृष्टिः एवं रूपेण अस्ति। राष्ट्रियशिक्षानीतिः 2020 भारत
आधारित शिक्षा व्यवस्थायाः विमर्शं करोति या सर्वेभ्यो उच्चगुणवत्तापूर्ण शिक्षां प्रदाय अमुं देशं निरन्तरं न्याययुक्ते अनुप्राणिते ज्ञानपूरितसमाजे च परिवर्त्य प्रत्यक्षरूपेण योगदानं ददाति। सामान्यतः अत्र विचार आयाति मैकाले महोदयानाम् एकं वाक्यं। मैकाले महोदयस्य आशय आसीत् तस्मिन् समये यत् शिक्षा व्यवस्था एतादृशी भवेत् यत् ये केऽपि पठिष्यन्ति तत्र स्वरूपं तु भारतीयवत् एव, परन्तु तस्य चिन्तनं विचार वा बौद्धिकशक्ति आङ्ग्लवत् एव। परन्तु NEP 2020 तस्य पूर्णरूपेण विपरीतं वदति। अस्माकं भारते यदस्ति भारतीय गुणसम्पन्नानां जनानां वा गुणसम्पन्नस्य समाजस्य निर्माणार्थम् अत्र शिक्षा व्यवस्था प्रकल्पिता भवतु, तदर्थम् अत्र उल्लेखः अस्ति। नीतेः 11 मुख्यबिन्दवः सन्ति। विद्यालयीय शिक्षा, द्वितीयरूपेण उच्चशिक्षा, तृतीये शिक्षकशिक्षा, चतुर्थे व्यावसायिक शिक्षा, पंचमे वृत्तिपरक शिक्षा, षष्ठे राष्ट्रीयानुसंधान संस्था, सप्तमे शिक्षायां प्रौद्योगिकी, अष्टमे प्रौढ़ शिक्षा, नवमे भारतीय भाषाणां प्रोन्नयनं, दशमे शिक्षायां वित्तपोषणम् एवं एकादशे राष्ट्रीय शिक्षा आयोग। अत्र एते ये मुख्य बिन्दवः सन्ति, एतेषां विषये एव राष्ट्रीय शिक्षा नीतौ चर्चा अस्ति वा उल्लेखः वर्तते। एतेषु क्षेत्रेषु अधिकं बलं प्रदत्तम् अस्ति राष्ट्रीय शिक्षा नीतौ 2020 मध्ये। अत्र आशय अस्ति अस्माकं या शिक्षा व्यवस्था अधुना प्रचलति सा शिक्षा व्यवस्था सम्पूर्ण असमीचीना इति न, परन्तु आधुनिकेन सह अस्माकं भारते प्राचीनता या वर्तते प्राचीन तथ्यैः सह यदि मेलनं भवति तर्हि अस्माकं देशे शिक्षा आधारितानां जनानां कौशलज्ञानम् अधिकम् एवं उपयुक्तं भवितुम् अर्हति। अस्माकं भारते यत् आवश्यकं तद् अनुरूपस्य समाजस्य निर्माणं भवितुम् अर्हति। राष्ट्रीय शिक्षा नीतौ अत्र भारते एका महती समस्या अस्ति। अध्ययन प्रसंगे सर्वदा एव आयाति यत् भाषा प्रान्ताधारेण भाषाः भिन्नाः सन्ति। तर्हि कां भाषां पठामः? भाषाः सन्ति, त्रिभाषासूत्रं तु वर्तते एव, परन्तु तिसॄणां भाषाणाम् आधारेण सर्वं ज्ञानं प्राप्तुं नार्हति छात्रः। तर्हि एतस्याः समस्यायाः दूरीकरणार्थं राष्ट्रीय शिक्षा नीतौ उल्लेखः अस्ति यत् सर्वाः भारतीयभाषाः अस्माकं प्रगतिपथे यथा भवेयुः तदर्थं कार्यं करणीयम्। भारतीयभाषाणां प्रगत्यर्थम् उन्नयनार्थं कार्यं भवेत्। तत्र अस्माकं म्यूजियं निर्माणविषये भवतु, अस्माकं चलचित्रनिर्माणविषये भवतु, अध्ययनसमये वा अध्ययनात् अनन्तरं छात्राः इच्छन्ति चेत् अपरां भाषाम् अध्येतुम् अवसरविषये भवतु, एवं बहुविधप्रकल्पना वर्तते। येषाम् आधारेण छात्राः सर्वासु भाषासु ज्ञानम् अर्जयितुं शक्नुवन्ति। राष्ट्रीय शिक्षा नीतौ भारतीय ज्ञान परंपरा या राष्ट्रीय शिक्षा नीति अस्ति तत्र भारतीय ज्ञान प्रणाल्याम् अधिकं महत्त्वं ददाति। राष्ट्रीय शिक्षा नीतौ अधिकं महत्त्वं प्रदत्तम् अस्ति। अत्र उद्देश्यं किं न समृद्ध भारत निर्माण विषये भावी नागरिकाणां कृते प्राचीन भारतस्य सामाजिक सांस्कृतिक ज्ञान प्रदान विषये च उल्लेखः वर्तते। समृद्ध भारत देशः तदा एव भवितुमर्हति यदि भारतीय नागरिकाः समृद्ध रूपेण चिन्तनं कर्तुम् अर्हा भवन्ति। भारतीय नागरिकाः तदा एव समृद्ध रूपेण चिन्तयितुं शक्नुवन्ति यदा स्वकीयया भाषया
स्वकीयायां संस्कृति आधारितां शिक्षां यदि अस्माकं प्रदानं भवति वा शिक्षा व्यवस्था यदि कल्पिता भवति, ते एव भावी नागरिकाः समाजं गत्वा अस्माकं सामाजिक एवं सांस्कृतिक ज्ञानं प्रचारं कृत्वा स्वकीयस्य विचारस्य अभिव्यक्तिं कृत्वा देशस्य प्रगत्यर्थमेव कार्यं साधयिष्यन्ति। अतः एतत् महत्त्वपूर्णं वर्तते। सामान्यतः यदि अधुना एतस्मिन् विषये बहु चर्चा अपि चलति यत् भारते शिक्षा व्यवस्थायां ये पाठ्यक्रमे ये विषयाः सन्ति ते विषयाः अनुपयुक्ताः। किमर्थम् अनुपयुक्ताः? केवलं कण्ठस्थीकरणार्थम् एते विषयाः सन्ति। केवलम् अध्ययनं कुर्वन्ति एवं कुत्र परीक्षायाम् एव लिखन्ति। परीक्षायाः अनन्तरं तस्य ज्ञानस्य प्रणयनं वा तस्य विचारस्य तत्र प्रयोगः समाजे न भवति। यदि एवं रूपेण शिक्षा व्यवस्था चलति तर्हि अस्माकं ज्ञानं भिन्नं, समाजः भिन्नं, कार्यं भिन्नम्, अस्माकं प्रदत्तं ज्ञानं यत् कक्षायां भवति तद् भिन्नम्। एतेन अस्माकं समाजः कदापि अग्रे भवितुं वा अग्रे गन्तुं न शक्नोति। यदि एवं रूपेण शिक्षा व्यवस्था भवति तर्हि समृद्धभारतस्य निर्माणं कदापि भवितुं नार्हति। भावी नागरिकाः ये भवन्ति वा भावी नागरिकाणां निर्माणं यदा अस्माकं शिक्षाद्वारा भविष्यति तेपि सामाजिकं ज्ञानं, सांस्कृतिकं ज्ञानं त्यक्त्वा एव केवलं कण्ठस्थीकरणम् एव करिष्यन्ति। कारणं प्रायोगिकं वा प्रयोगार्थं समाजः नास्ति। प्लाट्फार्म् तेषां कृते न लभ्यते एव। प्लाट्फार्म् अभावे एव ते अग्रे सर्तुम्, अग्रे गन्तुं न शक्नुवन्ति। समानरूपेण इयं नीतिः भारतीयसमाजस्य सामाजिकतायाः विषये अध्ययनं कर्तुं बलं प्रयच्छति। अस्माकं भारतीयसमाजः कीदृशः, भारतीयसमाजे कथं व्यवस्था आसीत्, भारतीयसामाजिकजनाः कथं पूर्वे आसन्, एतत् सर्वं ज्ञानं छात्राणां वा जनानां वा नागरिकाणां भवेत् एव। सामाजिक ज्ञानं भवति चेत् ते समाजस्य प्रगत्यर्थं कार्यं कर्तुं शक्नुवन्ति। अतः शिक्षा व्यवस्था द्वारा भारतीय समाजस्य एवं सामाजिकतायाश्च विषये अध्ययनं कर्तुम् इयं नीति बलं यच्छति। आधुनिक शिक्षा संदर्भे अस्याः भारतीय ज्ञान परंपरायाः रक्षणं संवर्धनं च कथं कर्तुं शक्यते तदर्थं समुचित उपायः करणीयः इति शिक्षा नीतिः प्रतिपादयति। शिक्षा नीति प्रायशः सर्वेपि एतस्मिन् विषये जानन्ति एव। अस्माकं पूर्वजानां या संस्कृति, अस्माकं पूर्वजानां या अस्माकं कार्यशैली अधुना लुप्तप्राया, कौलिकवृत्ति लुप्तप्राया। पितृव्यानां वा पूर्वजानां गौरवगाथा अधुना कुत्रापि पाठनं वा गौरवगाथायाः पाठनं कुत्रापि न भवति। तर्हि कथं वा अस्माकं चिन्तनं तद्वद् भवितुम् अर्हति? ये प्राचीनाः आसन् येषां गौरवगाथां अग्रिमपीढीतः ये जनाः आगच्छन्ति तेषां कृते न यच्छामश्चेत् तेषां मानसिकविकासः सन्तुलितरूपेण भवितुं नार्हति, भारतीयवत् एव भवितुं नार्हति। अतः शिक्षानीतौ भारतीयपरम्परा विषये उल्लेखः वर्तते। अधुना भारतीयपरम्परायां किम् अस्ति किञ्चित् जानीमः। सर्वप्राचीनतमा इयं भारतीयज्ञानप्रणाली। अत्र अहम् एकं स्पष्टीकर्तुम् इच्छामि। भारतीयज्ञानप्रणाली इति कथनेन कोऽपि एकविषयः नास्ति, एका भाषा नास्ति, एकं तथ्यं नास्ति वा एकः विचारः नास्ति। भारतीयज्ञानप्रणाली इति कथनेन सम्पूर्णे आभारते प्राचीनरूपेण प्राचीनं तथ्यं यदस्ति तत् तथ्यमेव भारतीयज्ञानप्रणाली। तत् तथ्यम् अस्माकं केरल प्रान्ते भवितुम् अर्हति, उत्कले भवितुम् अर्हति, राजस्थान प्रान्ते भवितुम् अर्हति,
यूपी प्रान्ते भवितुमर्हति, कुत्रापि वा। अत्र भाषा प्रतिबन्धकरूपेण नास्ति, परन्तु अस्माकं पूर्वजानां यदस्ति सा एव भारतीयज्ञानप्रणाली। विश्वस्थ सर्वज्ञानानाम् आधार इत्यपि वक्तुं शक्यते। इयं या ज्ञानप्रणाली विश्वस्थ सर्वज्ञानानाम् आधार, एतदर्थम् एव वक्तुं शक्यते पूर्वे भारतं प्रति चीनतः तिब्बततः जनाः आगत्य पठन्तः आसन्। अत्रत्य ज्ञानप्रणालीं स्वीकृत्य एव सर्वत्र वा विदेशे एव प्रचारं कृतवन्तः। अतः एतस्य वा ज्ञानप्रणाल्याः आधार अस्माकं वर्तते इति वक्तुं शक्यते। वैदिककालात् इयं भारतीयज्ञानप्रणाली धाराप्रवाहेण प्रचलति एव। एतदर्थं तु विश्वस्य जनाः भारतं विश्वगुरु इति आमनन्ति स्म। अत्रस्थं निहितं सर्वमपि ज्ञानं सारगर्भकं जीवनोपयोगी वैज्ञानिकं च। वैदिककालात् इयं भारतीयज्ञानप्रणाली प्रारब्धा, यस्याः आधारस्तम्भः वेदः। चतुर्षु वेदेषु भारतीयज्ञानप्रणाल्याः ज्ञानराशिः सन्निहिता वर्तते। तदर्थम् उल्लेखः अस्ति विष्णुपुराणे, अङ्गानिश्चत्वार वेदा मीमांसा न्यायविस्तरः पुराणं धर्मशास्त्रं च विद्याः हेता चतुर्दशः। आयुर्वेद धनुर्वेद गान्धर्वश्चैव ते त्रयः अर्थशास्त्रं चतुर्थं तु विद्या ह्यष्टादशैवता। अस्माकं चत्वार वेदाः सन्ति, चत्वार उपवेदाः सन्ति। एते सर्वेपि भारतीय ज्ञानराशिमेव अभिवर्धयन्ति। यदि एवं वदामः, सम्पूर्ण भारतीय ज्ञानराशि अत्र निहिता अस्ति। महाभारते एकः श्लोकः वर्तते, धर्मे च अर्थे च कामे च मोक्षे च भरतर्षभ, यद् इह अस्ति तदन्यत्र यन्यः अस्ति न तत्क्वचित्। एषः श्लोकः भारतीय ज्ञानप्रणाल्याः महत्त्वम् अभिवर्धयति। अत्र स्पष्टरूपेण उल्लेखः वर्तते, महाभारते अयं श्लोकः अस्ति। अत्र स्पष्टरूपेण उल्लेखः अस्ति यत् यत् यः अस्ति, अर्थात् महाभारते यदस्ति, यः विचारः वर्तते, यत् तत्त्वम् अस्ति वा तथ्यम् उल्लेखितमस्ति, तत् कदाचित् भवितुमर्हति। यन्यः अस्ति अर्थात् यत्र नास्ति चेत्, महाभारते उल्लेखः नास्ति चेत् अन्यत्र कुत्रापि तत् तथ्यं भवितुं नार्हति। तस्य तत्त्वस्य तस्य तथ्यस्य उल्लेखं प्राप्तुं न शक्नुवन्ति। अयं श्लोकः स्पष्टयति, सर्वं ज्ञानम् अस्माकं भारतीय संस्कृत साहित्ये लिपिबद्धरूपेण वर्तते एव। किमपि नास्ति, एतादृश कोऽपि विचारः नास्ति यत् अत्र महाभारते तस्मिन् विषये उल्लेखः नास्ति वा तत्र टङ्कितरूपेण नास्ति। यदि शिक्षानीति आधारेण किञ्चित् प्राक्कालं पश्यामः, विविध आयोगानां यदि प्रतिवेदनम् अनुशीलयामः, तर्हि तत्रापि भारतीय ज्ञानप्रणाली विषये सामान्यरूपेण उल्लेखः वर्तते स्म। स्पष्टता नासीत्, परन्तु उल्लेखः वर्तते। यथा विश्वविद्यालय आयोगे कलायाः विकासाय कलाशिक्षणं प्रति बलं प्रदत्तम्, अर्थात् कलायाः विकासम् अस्माकं करणीयम् इति उल्लेखः वर्तते। माध्यमिकशिक्षा आयोगः वदति, अस्माकं देशः ग्रामबहुलदेशः, अतः ग्रामीणशिक्षायाः विकासं कर्तुम् आयोगेन महत्त्वं प्रदत्तम्। ग्राम्यजीवनम् उन्नतं विधातुं कृषिशिक्षायाः, उद्यानकलायाः, पशुपालनस्य, कुटीरोद्योगानां च शिक्षायां समावेशः स्यादिति उक्तम्। बालिकानां कृते गृहविज्ञानविषये शिक्षाप्रदानं करणीयमिति अयम् आयोगः अभिप्रेत्। अत्र स्पष्टरूपेण माध्यमिकशिक्षा आयोगः वदति, ग्रामीणस्तरात् एव अस्माकं देशस्य विकासः भवेत्। ग्रामीणस्तरीयाणां वा ग्रामीणस्तरे येषाम् आवश्यकता अस्ति तेषां विषयाणां समावेशः पाठ्यक्रमे भवेत्। तेषां विषयाणां समावेशः पाठ्यक्रमे
तेषां स्थानं प्रदातव्यमेव। भाषासन्दर्भेऽपि माध्यमिक आयोगः वदति यत् या शास्त्रीयभाषा वर्तते अर्थात् संस्कृतभाषा, संस्कृतभाषा अपि अस्माकं कक्षायां पाठनीयं वा भाषायाः अध्ययनं भवेत्। संस्कृतभाषा सर्वासां भाषाणाम् आधारभूता अस्ति, अतः संस्कृतं विना भारतीयज्ञानपरम्परायाः कल्पना अपि भवितुं नार्हति। संस्कृतभाषा एतादृशी एका भाषा अस्ति, संस्कृतं त्यजामश्चेत् कदाचित् भारतीयज्ञानपरम्परायाः कल्पना अपि भवितुं नार्हति। राष्ट्रीय शिक्षा आयोग बालानां सामाजिक नैतिक आध्यात्मिक मूल्यानां विकासाय प्राधान्यं अददत्। एतेषां सामाजिक नैतिक आध्यात्मिक मूल्यानां स्रोतांसि भवन्ति वेद पुराण दर्शनादीनि भारतीय प्राचीनशास्त्राणि। मुख्यरूपेण ये आयोगाः सन्ति तेषु आयोगेषु प्रमुख आयोगः भवति राष्ट्रीय शिक्षा आयोगः। तत्रापि अस्माकं सामाजिक नैतिक मूल्यानाम् उपरि उल्लेखः अस्ति एवं तेषां मूल्यानाम् आधारस्तम्भ वा उत्पत्ति वा प्राप्ति वेदपुराणादीनि यानि ये ग्रन्थाः सन्ति तेषु ग्रन्थेषु एव उपलभ्यते वा तेषु ग्रन्थेषु एव प्राप्तुं शक्यते। अतः तदर्थम् अस्माकं राष्ट्रीय शिक्षा आयोगः अपि वदति यत् अस्माकं बालानां सामाजिक नैतिक विकासार्थम् अत्र प्राधान्यं भवेत् एव। राष्ट्रीय शिक्षा नीति आधारेण भारतीय ज्ञानपरम्परायाः उद्देश्यं किम् अस्ति? राष्ट्रीय शिक्षा नीतौ तु उल्लेखः वर्तते यत् भारतीय ज्ञानपरम्परायाः प्रणयनं करणीयं, शिक्षा व्यवस्थायां समावेशः भवेत् एव। तर्हि अत्र किम् उद्देश्यमस्ति? प्रथमम् उद्देश्यं छात्रेषु भारतीयचेतनायाः जागरणं। भारतीयाः ये भवन्ति तेषु भारतीयतायाः जागरणम्। एतत् अत्यन्तं दुःखदं वर्तते यत् अधुना शिक्षां प्राप्य एकेपि गच्छन्ति, प्रमाणपत्रं तु वर्तते, सर्टिफिकेट् तेषां हस्ते अस्ति, परन्तु तेषां चिन्तनं तद्वद् नास्ति, भारतीयवत् चिन्तनं नास्ति। ये केऽपि पठन्ति सर्वे केवलं नियुक्त्यर्थमेव पठन्ति। यदि वैदिककालं गच्छामः, वैदिककाले ज्ञानस्य प्राधान्यता आसीत्। ये ज्ञानिनः आसन् तेषां कृते एव नियुक्तिव्यवस्था प्रकल्पिता आसीत्, परन्तु सम्प्रति तथा नास्ति। सम्प्रति अङ्कव्यवस्था वर्तते। ये अधिकान् अङ्कान् प्राप्नुवन्ति तेषां कृते नियुक्तिव्यवस्था अस्ति। अतः अङ्कानां प्राप्त्यर्थमेव छात्राः अध्ययनं कुर्वन्ति, ज्ञानार्थं न। अङ्कानां प्राप्त्यर्थमेव परीक्षां लिखन्ति, ज्ञानस्य अभिवर्धनार्थं न। यदि अङ्कानाम् उपरि बलं भवति तर्हि स्वतः एव अस्माकं विचारधारा, अस्माकं चिन्तनं स्वतः एव पृष्ठे गमिष्यति। अधुना तद्वदेव समाजे दृश्यते। सर्वेपि 90%, 99%, 100% इति पर्सेंट आवश्यकं, पर्सेंट पृच्छन्ति। कियत् गभीरं ज्ञानमस्ति, शास्त्रेषु गाम्भीर्यं किम् अस्ति तस्मिन् विषये कोऽपि न पृच्छति। तदर्थम् अधुना शिक्षां प्राप्य छात्राः केवलं नियुक्त्यर्थम् एव प्रचेष्टां कुर्वन्ति, अन्यत् किमपि कर्तुं न शक्नुवन्ति। भारतीय चेतना वा भारतीय चिन्तनं तथा नासीत् पूर्वे। भारतीय चिन्तनम् आसीत् ज्ञानं तर्क आधारेण, शास्त्रार्थ आधारेण, वादविवाद आधारेण एव तेषां परीक्षणं भवति स्म। परन्तु अधुना तथा नास्ति। अधुना केवलं लिखितपरीक्षा, तत्रापि किमस्ति न, यः अधिकान् अङ्कान् प्राप्नोति तस्य कृते एव नियुक्ति। अतः एवं रूपेण चिन्तनं न करणीयम्। एषा व्यवस्था समीचीना नास्ति, परिवर्तनम् अपेक्ष्यते। अतः भारतीय ज्ञानपरम्परायाः समावेशः भवेत्। तदर्थम् एतद् उद्देश्यमस्ति छात्रेषु भारतीयचेतनायाः जागरणम्। द्वितीयम् उद्देश्यमस्ति छात्राः सुसमृद्धभारतस्य इतिहासं ज्ञातुं समर्थाः भवेयुः।
यद्यपि आरोपो नास्ति तथापि सम्प्रति इतिहासविषये वा इतिहासे ये विषयाः सन्ति वा येषां विषयाणाम् अध्ययनं भवति पठित्वा पूर्वजानां ज्ञानं न भवति तेषां तत्र गौरवगाथा नास्ति कथम् अभवत् किमर्थम् अभवत् यदि एवम् अभवत् अग्रे किं भवितुम् अर्हति इति इतिहासं ज्ञात्वा अग्रे सर्तुं तेषां कृते अवसरः नास्ति अतः भारतीय ज्ञान परंपरा आधारेण अस्माकम् अध्ययनं भवति चेत् प्राचीने किम् आसीत् अधुना किं भवति अग्रे किं भवितुम् अर्हति इति सुस्पष्टरूपेण मार्गदर्शनं प्राप्तुं शक्नुवन्ति छात्राः। तृतीयमुद्देश्यमस्ति छात्रेषु कुशलतायाः सर्जनात्मकतायाः योग्यतायाश्च विकासः। केवलम् अध्ययनेन कुशलता नायाति केवलं 99% प्राप्ति भवति चेत् कुशलता नायाति कुशलता तदा एव आयाति यदा समाजे गत्वा सः किमपि करोति समाजस्य कृते अवदानं भवति समाजे गत्वा किमपि उपस्थापयति तर्हि कुशलतायाः प्रदर्शनं कर्तुं शक्नोति नूतनरूपेण सर्जनात्मक क्षमता भवेत् योग्यता या वर्तते योग्यतायाः अभिवृद्धिः भवति चेत् सः समाजे प्रतिष्ठितः भवितुम् अर्हति तर्हि एवं रूपेण विकासं कर्तुम् अस्माकं भारतीयज्ञानपरम्परायाः आवश्यकता अस्ति। चतुर्थे उत्तमनागरिकाणां निर्माणम्। उत्तमनागरिकः कः सर्वदा एव अस्माकं कृते प्रश्नसूचकम् एव प्रयच्छति। उत्तमनागरिकः कः केवलं धनार्जनं करोति चेत् उत्तमनागरिकः न उत्तमनागरिकः सः यः मानवधर्माधारितं कार्यं करोति मानवस्य मानवत्वम् आधारीकृत्य कार्यं करोति चेत् सः उत्तमनागरिकः। तर्हि तद्वद् उत्तमनागरिकाणां निर्माणं कर्तुम् एव अस्माकं भारतीयपरम्परायाः आवश्यकता अस्ति वा तत्र शिक्षाव्यवस्थायां सम्मिश्रणार्थम् उद्देश्यं वर्तते। नागरिकेषु पंचमम् उद्देश्यं नागरिकेषु आध्यात्मिकतायाः जागरणम्। वास्तविकरूपेण साम्प्रतिकजगति सर्वेपि धनपिपासवः भवन्ति धनम् आवश्यकम् कथं वा प्राप्तुं शक्यते तदर्थमेव प्रयासः तदर्थमेव कार्यं तत्र दानं भवतु आवश्यकता कस्यापि अस्ति तस्य कृते साहाय्य भवतु तस्मिन् विषये कोऽपि न चिन्तयति। भगवच्चिन्तनं तु दूरे एव आध्यात्मिक इत्युक्ते भगवच्चिन्तनं केचन तु नास्तिकाः अधुना अधिकरूपेण वदन्ति एतत् न करणीयम् एतत् नावश्यकम् एतत् न भवेत् एव परन्तु भवेत् चेत् अस्माकं मानसिकस्थितिः दृढा भविष्यति। आध्यात्मिकवादिनः ये भवन्ति तेषां मानसिकस्थितिः दृढा भवति अनिष्टे सत्त्वेपि कोलाहलं न कुर्वन्ति क्रोध किं झटिति एव क्रोधः न आयाति साम्य भावनाम् एव स्थापयन्ति। यथा अस्माकं गीतायाम् एकः श्लोकः वर्तते दुःखेषु अनुद्विग्नमना सुखेषु विगतस्पृहा वितराग भयक्रोध स्थितिधि मुनि तादृशरूपेण वा तादृशी भावना एव तत्र आगमिष्यति यदि आध्यात्मिकचेतनायाः वा आध्यात्मिकतायाः जागरणं भवति। षष्ठ उद्देश्यं भवति भारतीयसंस्कृतेः परम्परायाश्च संरक्षणम्। एतद् अवश्यमेव करणीयम् एतदर्थमेव एतस्य उल्लेखः वर्तते। भारतीयसंस्कृतिः अद्य विलुप्तप्राया। संस्कृतिः अस्माकम् आन्तरिकी वर्तते सभ्यता बाह्या अस्ति। संस्कृति परंपरातः आयाति सभ्यता बहिः दृष्ट्वा एव आचरामः वा ग्रहणं कुर्मः। संस्कृति भाषा आधारिता अस्ति सभ्यता केवलं ये बहिस्थाः सन्ति यत् आवश्यकं तत् अनुरूपमेव परिवर्तितं भवति। अधुना यत्किमपि भारते पश्यामः कदाचित् संस्कृति स्वल्पा एव तत्र सभ्यता अधिकता आधिक्येन दृश्यते। भारतीय संस्कृतेः संरक्षणम् अवश्यमेव करणीयम्। सर्व उत्तमा संस्कृति इयं भारतीय संस्कृति। प्राचीना वैदेशिकाः आगत्य अपि अत्र किं कुर्वन्ति संस्कृतिम् आधारीकृत्य एव कार्यं कुर्वन्ति
परन्तु अस्माकं भारते तथा नास्ति। शिक्षाव्यवस्था माध्यमेन एतस्य परिवर्तनं करणीयमेव। तदर्थमेव भारतीयज्ञानपरम्परायाः उल्लेखः अस्ति वा अस्माकं कक्षायां वा शिक्षाव्यवस्थायां प्रणयनार्थं तत्र किं सूचना वर्तते। पुनः सप्तमरूपेण मानवीयमूल्यानाम् अवबोधनं। मानवीयमूल्यं प्रायतः ह्रासप्रायः वर्तते। साहाय्यं न करोति, सर्वे अपरमेव आरोपं कुर्वन्ति, सर्वेपि आरोपं कुर्वन्तः भवन्ति। एतत् मानवीयमूल्यं नास्ति। यथा अस्माकं साम्यता भवेत्, परस्परसहयोगेन यथा कार्यं भवितुमर्हति, तदर्थं सहयोगभावना मानवीयमूल्यं नित्यन्तम् आवश्यकमेव। अष्टमम् उद्देश्यं भारतीयज्ञान विज्ञानादिविषये परिचयप्रदानम्। अस्माकं भारतीयज्ञानम् एवं विज्ञानं बहु प्राचीनं दृढम्। अग्रे किञ्चित् तस्मिन् विषये चर्चयामः अधिकम्, अतः परिचयं भवेत् सर्वेषामेव। अग्रे प्राचीनभारतीयशिक्षापद्धतेः ज्ञानसम्पादनं। प्राचीनभारतीयशिक्षापद्धतिः यादृशी आसीत्, सा पद्धतिः समीचीना अस्ति चेत् अस्माकं छात्राः जानीयुः, अस्माकं नागरिकाः जानीयुः। तदर्थम् अत्र भारतीयज्ञानपरम्परा अस्ति। दशमे संस्कृतवाङ्मये विद्यमानानाम् आधुनिकविषयाणां ज्ञानं। केवलं संस्कृतवाङ्मये संस्कृतभाषा नास्ति। केचन एवं रूढीभूतरूपेण स्वीकृतवन्तः यत् संस्कृतवाङ्मये इत्युक्ते संस्कृतभाषा वर्तते, परन्तु संस्कृतवाङ्मये भाषा नास्ति। संस्कृतवाङ्मये संस्कृत आधारित वा संस्कृतभाषायां लिखितविषयाः सन्ति। तेषां विषयाणां परिचयः भवेत्, तेषां विषयाणां ज्ञानम् अन्येषु वा सामाजिकजनानामपि भवेत्। अतः तदर्थमेव कार्यं करणीयम्। विविधेषु एकादशम् उद्देश्यं विविधेषु आयोगेषु ज्ञानप्रणाल्याः अन्वेषणं। किञ्चित् पूर्वेपि उक्तवान् यत् ये आयोगाः सन्ति तत्रापि अस्माकं भारतीयज्ञानप्रणालीविषये उल्लेखः अस्ति। यद्यपि भारतीयज्ञानप्रणाली इति शब्दः नासीत्, परन्तु उल्लेखः वर्तते। अतः अन्वेषणं कृत्वा तस्य प्रणयनं कथं भवितुमर्हति, तदर्थमपि तदपि उद्देश्यमेकम् अस्ति। द्वादशं समग्रे विश्वे प्राचीनभारतीयज्ञानप्रणाल्याः महत्त्वप्रतिपादनम्। अस्माकं भारतदेशः विश्वगुरु आसीत्। किमर्थम् आसीत् न भारतीयज्ञान आधारित देश वा प्राधान्यता कारणात्। अधुना पुनः विश्वगुरुरूपेण स्थापयितुं, विश्वे एतस्य प्रचारं कर्तुम् अस्माकं प्राचीनभारतीयज्ञानपरम्परायाः ज्ञानम् आवश्यकमेव। त्रयोदशम् आधुनिकशिक्षायां प्राचीनभारतीयज्ञानप्रणाल्याः उपयोगः। आधुनिकशिक्षा अधुना चलति, तत्रापि प्राचीनभारतीयज्ञानप्रणाली कथं तस्य उपयोगः भवितुमर्हति, तदर्थमेव अस्माकम् उद्देश्यं वर्तते एवं कार्यमपि चलति। चतुर्दशे प्राचीन आधुनिकज्ञानयोः समन्वयसम्पादनं। भारतीयज्ञानप्रणाली केवलं प्राचीनविषये न वदति, उभयोर्मध्ये सामञ्जस्य स्थापनार्थमपि सूचयति, समन्वयसम्पादनार्थमपि सूचयति। अग्रे भारतीयज्ञानपरम्परायाः मूलं यत् संस्कृतं, तस्मिन् विषये एव किञ्चित् विचारयामः। अत्र एकं विचारं प्रकटयामि, कदाचित् सर्वे जानीयुः, तथापि महत्त्वपूर्णोऽयं विषयः इति कारणात् किञ्चित् सूचयामि। सर्वेपि वदन्ति वा वदन्तः भवन्ति, सर् ज्ञान सर्वं ज्ञानं संस्कृते अस्ति। एतत् प्रणयनादनन्तरम् एव वदन्ति अत्र उल्लेखः अस्ति, तत्र उल्लेखः अस्ति। परन्तु संस्कृतज्ञाः प्रथमे किमर्थं न सूचयन्ति यत् अस्माकं विषयः अत्रापि अस्ति इति। एवं रूपेण शङ्का सर्वेषां कदाचित् चिन्तनं वा चिन्तनस्तरे आगन्तुं शक्नोति। एषा शङ्का भवितुम् अर्हति एव। परन्तु एतस्याः शङ्कायाः समाधानम् एवं वर्तते, येषां चिन्तनम् आयाति तेषां कृते अहं वच्मि वा सूचयामि। अस्माकं भारतदेशः सुप्रतिष्ठितः आसीत् संस्कृतभाषा कारणात्, परन्तु यदा आङ्ग्लीयाः आगतवन्तः, आङ्ग्लीयानां प्रभावे
प्रायशः संस्कृत भाषा विलुप्त प्राय अभवत्। केचन तु मध्ये मृतभाषा इति उक्तवन्तः, अधुना परन्तु न वदन्ति, मध्ये केचन मृतभाषा इति उक्तवन्तः। किमर्थं मृतभाषा इति उक्तवन्तः? न, संस्कृतभाषायाः प्रचलनार्थम् अस्माकं प्रतिबन्धकरूपेण ये आङ्ग्लीयाः आसन् ते नाशं कृतवन्तः। सम्प्रति संस्कृतस्य अध्ययनं कृत्वा, आदौ संस्कृतं जानीमश्चेत् संस्कृतभाषाज्ञानम् आवश्यकम्। संस्कृतभाषाज्ञानम् एव चलति। संस्कृतभाषाज्ञानादनन्तरं यदा वयम् अनुसन्धानं प्रति गच्छामः तदा एव एतेषां तथ्यानाम् उपस्थापनं कर्तुं शक्नुमः। संस्कृतभाषा यदि आदितः भवति तर्हि अवश्यमेव तथ्यानाम् उपस्थापनं यथा वैज्ञानिकाः कुर्वन्ति, यथा अस्माकं विद्वांसः कुर्वन्ति, तथा संस्कृतज्ञाः अपि कर्तुं शक्नुवन्ति। परन्तु सर्वे तु प्रथमस्तरात् एव संस्कृतभाषायाः लेशमात्र उल्लेखः नास्ति। कदाचित् ते सप्तमी अष्टमी नवमीतः एव तस्याः भाषायाः अध्ययनस्य प्रारम्भः भवति। तर्हि भाषा अध्ययने एव समयः गच्छति। कदा वा अस्माकं विषयज्ञानं प्रति तादृशं दृढं ज्ञानं भवितुमर्हति यत् भाषां त्यक्त्वा विषयं पठित्वा एव तथ्यानाम् उपस्थापनं कर्तुं शक्नुमः। अधुना परन्तु चलति। अधुना सर्वेपि संस्कृतभाषां ज्ञात्वा तदुपरि कार्यं कुर्वन्ति। तदर्थमेव अस्माकं विचारधारायाम् एतत् वर्तते। भारतीयज्ञानपरम्परायाः मूलं संस्कृतं, सस्पष्टं सयुक्तिकम् एव अस्माकम् अत्र उल्लेखः अस्ति। अत्र किमर्थं मूलं संस्कृतमिति उपस्थापनार्थम् अत्र ये विषयाः सन्ति किञ्चित् स्पष्टयामः। पूर्वजाः ये केपि अस्माकम् आसन् ते वैज्ञानिकाः। किमर्थं वैज्ञानिकाः? न, प्रयोगशालावत् यज्ञशालायां तपश्चारणमाध्यमेन एव नूतनानां विज्ञानानां, नूतनानां तथ्यानाम् उपस्थापनं कृतवन्तः। तेषु गणितं, चिकित्साशास्त्रं, प्राणिविज्ञानं, भौतिकविज्ञानं, ज्योतिषादीनि विज्ञानानि समुन्नतानि सन्ति एव अस्माकं संस्कृतवाङ्मये। प्रमुखरूपेण एते वैज्ञानिकाः भवन्ति। सर्वे सन्ति, परन्तु प्रमुखरूपेण केचन भवन्ति, यथा वैज्ञानिकाश्च कपिलः, कणादः, सुश्रुतस्तथा चरक, भास्कराचार्य, वराहमिहिरः, सुधी, नागार्जुन, भरद्वाज, आर्यभट्ट, वसुर्बुध, ध्येय, वेङ्कटरामश्च विज्ञारामानुजादयः। एते वैज्ञानिकाः प्रयोगशालायां यज्ञशालायाम् एव वैज्ञानिकं तथ्यम् उपस्थापितवन्तः। अस्माकं भारतीय संस्कृत साहित्ये सर्वम् अस्ति। यथा समाजशास्त्रं वर्तते, मनोविज्ञानम् अस्ति, अर्थशास्त्रम् अस्ति, चिकित्साशास्त्रं वर्तते, दर्शनं, प्रबन्धनं, प्रशासनं, राजनीतिः, जीवविज्ञानं, न्यायव्यवस्था, दण्डविधि, पर्यावरणविज्ञानं, खगोलशास्त्रं, धातुविज्ञानं, वास्तुशास्त्रं, भारतीय वैदिक गणितशास्त्रं, कृषिविज्ञानं, अभियांत्रिकी, कला, शिल्पं, भारतीय संस्कृतिः, भारतीय परंपरा, भारतीय भाषा, लोकोक्ति, सर्वेपि विषयाः अत्र सन्ति। वयम् अध्ययनं न कुर्मः, न जानीमः। अध्ययनं कुर्मः तर्हि अस्माकं ज्ञानं भविष्यति। केषाञ्चन विषयाणां विषये अत्र उपस्थापनमस्ति। अस्माकं प्रमुखरूपेण वेदाः सन्ति। सम्प्रति अस्माकं यथा किं वदामः, सम्पूर्णज्ञानस्य आधारस्तम्भ वा सम्पूर्णज्ञानराशेः सम्मिश्रितम् अस्ति अस्माकं वेदेषु। ज्ञानराशिः सम्मिश्रिता अस्ति अस्माकं वेदेषु। 4 वेदाः सन्ति। ऋग्यजुः अथर्व इति भेदेन अस्माकं एतदपि भेद स्थूलरूपेण वा स्थूलबुद्धिसम्पन्नानां मानवानां कृते एव वर्तते। वेदः एकः एव, परन्तु स्थूलबुद्धिसम्पन्नानां मानवानां ग्रहणसौकर्याय एव बादरायण व्यासेन 4 विभक्ता। तत्रापि अस्माकं वेदरूपकस्य वृक्षस्य उपनिषदः भवन्ति शाखासदृश्यः। तासु शाखासु पुष्पितानि पुष्पाणि भवन्ति आरण्यकानि।
तेषामेव पुष्पाणां सौरभं भवन्ति ब्राह्मणग्रन्थाः। तर्हि वेदवृक्षः समग्रेऽस्मिन् धरातले कमनीयकल्पद्रुमरूपेण एव भाति। यथा वेदस्य प्राधान्यता तथैव उपवेदानामपि। चत्वारः उपवेदाः सन्ति, तेषां प्राधान्यता अपि तद्वद् वर्तते। यथा आयुर्वेद, धनुर्वेद, गान्धर्ववेद, अर्थशास्त्रम्। एते चत्वारः उपवेदाः अपि वेदस्य यथा वेदः यथा ज्ञानराशिं प्रकाशयति तद्वदपि उपवेदाः अपि स्वकीयं ज्ञानराशिम् अभिवर्धयन्ति वा प्रकाशयन्ति। वेदानां स्पष्टीकरणार्थम् अस्माकं वेदाङ्गानि सन्ति। षड्वेदाङ्गानि सन्ति। छन्दपादौ तु वेदस्य, हस्तौ कल्पत पठ्यते, ज्योतिषां नयनं चक्षु निरुक्तं श्रोत्रमुच्यते, शिक्षाघ्राणं तु वेदस्य, मुखं व्याकरणं स्मृतं, तस्मात् साङ्गम् अधीत्यैव ब्रह्मलोके महीयते। एतानि वेदाङ्गानि अपि वेदस्य स्पष्टीकरणार्थमेव सहायतां कुर्वन्ति। अत्र शिक्षा ग्रंथ भवतु, कल्प भवतु, व्याकरणं वा भवतु, प्रत्येकम् अङ्गस्य वा वेदाङ्गस्य माहात्म्यं वर्तते एवं स्पष्टताम् एव ते प्रकाशयन्ति। ज्ञानराशेः स्पष्टतामेव ते प्रकाशयन्ति। यथा अस्माकं वेदाङ्गानि सन्ति तद्वदेव चत्वारः उपाङ्गानि अपि सन्ति। न्यायः, मीमांसा, धर्मशास्त्रं, पुराणम्। एते चत्वारि उपाङ्गानि अपि भवन्ति। न्याय भवति प्रमाणैः अर्थपरीक्षणम्। केवलं सामान्यरूपेण यद् लिखितमस्ति तस्य ग्रहणं कुर्मः इति न, प्रमाणद्वारा एव अर्थनिर्णय कथं भवितुमर्हति नैयायिकाः सूचयन्ति। मीमांसाः धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनं। कः धर्मः? भवन्तः धर्म इति हिंदू धर्म, मुस्लिम धर्म, क्रिश्चियन धर्म इति न। धर्म इत्युक्ते मानव धर्म। धर्म इत्युक्ते अत्र मानव धर्म विषये अस्ति, यत् मानव धर्म कथं तस्मिन् विषये एव अस्माकं मीमांसा शास्त्रं वदति वा सूचयति। धर्मशास्त्रं श्रुति एवं च स्मृति उभयोः प्राधान्यता वर्तते। श्रुति तु अस्माकं वेद वर्तते, स्मृति भवति धर्मशास्त्रं। धर्मशास्त्रे न्यायिक व्यवस्था विषये एवं च सामाजिक व्यवस्था विषये तत्र उल्लेखः अस्ति। अर्थात् धर्मशास्त्रम् अध्ययनं कुर्मश्चेत् एतेषां ज्ञानं भवितुमर्हति। अन्तिमे पुराणं किं करोति? अस्माकं पुरातनस्य कल्पस्य उपस्थापनं करोति। पुराणं पुरातनस्य कल्पस्य उपस्थापनं करोति। अस्माकं पुराकाले किम् अभवत् तत्र लक्षणरूपेण अपि वर्तते। स्वर्गश्च प्रतिसर्गश्च वंशमन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणम्। सृष्टे एवं प्रतिसर्ग इत्युक्ते विलय, वंश, मन्वन्तर, वंशानुचरितम् एतेषां विषये एव अस्माकं कृते पुराणं सूचयति। पुनः यदि दर्शनशास्त्रम् आगच्छामः, विशालं दर्शनं, विस्तृतं दर्शनं, फिलोसफी इत्युक्ते सर्वम् एव अत्र अस्ति। तत्रापि आस्तिक नास्तिक भेदेन द्विधा वर्तते। सांख्य योग न्याय वैशेषिक मीमांसा वेदांत इति अस्माकं षड् आस्तिक दर्शनानि, एवं च चार्वाक जैन बौद्ध इति त्रीणि नास्तिक दर्शनानि सन्ति। अस्माकं संस्कृत जगति दर्शन तत्त्वं वा दार्शनिक तत्त्वं सर्वप्रमुखमस्ति। सृष्टि स्थिति लय विषये विभिन्न विचाराः सन्ति। तथ्यं वर्तते, युक्ति अपि तत्र उल्लेखिता अस्ति। केवलं सामान्यरूपेण ते न वदन्ति, सयुक्तिकं सौदाहरणम् एव तत्र स्पष्टीकुर्वन्ति। तार्किक युक्तिरूपेण उपस्थाप्य एव ते अवबोधयन्ति, एवं रूपेण अस्ति, एवं रूपेण एव भविष्यति।
अतः दर्शनस्य प्राधान्यता अपि अस्ति। दार्शने अपि बहु मूल्यानि वा तथ्यानि सम्मिश्रितानि सन्ति। प्राचीनं त्यक्त्वा किञ्चित् आधुनिकं यदि आगच्छामः तर्हि भारतीयज्ञानपरम्परासम्बन्धाः प्रासङ्गिकविषयाः अधुना सन्ति। विधिशास्त्रं पूर्वेपि अहं सूचितवान् एतस्मिन् विषये किञ्चित् अग्रे सरामः। विधिशास्त्रम् इत्युक्ते न्यायशास्त्रं। धर्मशास्त्रे एतस्मिन् विषये बहु उल्लेखः अस्ति इति पूर्वे सूचितवान्। अतः किमस्ति तत्र स्मृतिशास्त्रेषु विधिशास्त्रविषये उल्लेखः अस्ति। वर्णव्यवस्था भवतु, जातिव्यवस्था भवतु, अस्माकं न्यायव्यवस्था भवतु, सर्वेस्मिन् विषये उल्लेखः अस्ति। समाजशास्त्रं तत्रापि समाजशास्त्रविषये अपि अस्माकम् उल्लेखम् अस्ति। कुत्र न धर्मशास्त्रे। सामाजिकसन्तुलनाय, सामाजिकविकासाय, सामाजिकजनेभ्यः स्वकर्तव्यबोधनाय, सामाजिकहिंसानिवारणाय, संस्कारज्ञापनाय, पारिवारिक अधिकारज्ञापनाय, समाजे नारीपुरुषयोः आवश्यकता अवबोधनाय, न्यायिकव्यवस्था स्थापनाय च समाजशास्त्रं महदुपकारकं भवति। अतः एतेषां विषये स्पष्टीकरणार्थम् अस्माकं संस्कृतजगति यानि शास्त्राणि सन्ति तेषु शास्त्रेषु उल्लेखः वर्तते। यथा 14 विद्या वर्तते, ब्रह्मचारी प्रकरणमस्ति, विवाह संस्कार विषये उल्लेखः अस्ति, वर्णजाति विवेक प्रकरणं वर्तते, गृहस्थाश्रम धर्म प्रकरणमस्ति, स्नातक धर्म प्रकरणं वर्तते। एवं रूपेण धर्मशास्त्रे प्रकरणानि सन्ति, विषयाः सन्ति। एतेषां विषये स्पष्टीकरणार्थम् महिला अध्ययन केन्द्रम् अधुना चलति। बेटी बचाओ बेटी पढ़ाओ। महिलायाः सुरक्षा आवश्यकी अधुना चलति, परन्तु संस्कृत साहित्ये बहु प्राचीनकालादेव एतस्मिन् विषये उल्लेखः वर्तते। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवता। सामान्य रूपेण उल्लेखः नास्ति। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवता। नारीणां पूजनं करणीयम्। यदि नारीणां पूजनं भवति तत्र देवतुल्य वा अस्माकं साम्य भावना आगमिष्यति। अतः महिला अध्ययनार्थं ये विषयाः सन्ति, ये अस्माकं तत्र तथ्यानाम् आवश्यकता अस्ति, तानि तथ्यानि वा तत्सर्वं तथ्यम् अस्माकं संस्कृतसाहित्ये वर्तते। मनुश्रुतौ अपि अस्ति, भाषा अपि लिखति, नाना नारीं निष्फला लोकयात्रा। अस्माकं गरुडपुराणे अपि अस्ति, कार्येषु मन्त्री करणेषु दासी भोज्येषु माता शयनेषु रम्भा। अर्थात नारी स्थिति आधारेण परिवर्तिता भवति, कार्यं भिन्न भिन्न रूपेण करोति। अतः एतेषु विषयेषु ज्ञानम् आवश्यकं चेत् संस्कृत साहित्यं वा संस्कृतं शास्त्रमेव मूलरूपेण आधारस्तम्भः भवितुम् अर्हति। अग्रे रकेट् विज्ञानं। केचन वदन्ति आधुनिकाः एव अस्माकं विज्ञानस्य उपस्थापनं कुर्वन्ति, परन्तु रकेट् विज्ञानविषये अस्माकं संस्कृतजगति अपि उल्लेखः वर्तते। संस्कृत शास्त्रेषु अपि एतस्मिन् विषये उल्लेखः वर्तते। अस्माकं भारद्वाज शास्त्रे पुस्तके अपि तत्र उल्लेखः अस्ति। घटनात्रयशङ्कुविषये अपि तत्र उल्लेखः वर्तते। अग्रे आयुर्विज्ञानम्। आयुर्वेदे तु सम्पूर्णरूपेण भारतीय संस्कृतभाषायामेव लिखितमस्ति। चरकसंहिता भवतु अथवा अस्माकं सुश्रुतसंहिता भवतु, तत्सर्वम् अस्माकं संस्कृतसाहित्ये वा संस्कृतभाषायामेव लिखितमस्ति। अतः अधिकं न किमपि। मूल्यशिक्षा। मूल्यविषये अस्माकं संस्कृतजगति एव वर्तते। शीलेन हि त्रयो लोका शक्या जेतुं न संशय, न हि किञ्चित् साध्यं वै लोके शीलवतां भवेत्। मूल्यज्ञानम् आवश्यकं। मूल्यविषये संस्कृतसाहित्यम् अवश्यं पठनीयं। संस्कृते लिखितं यद् साहित्यमस्ति, विशालं साहित्यं, प्रत्येकं साहित्ये अस्माकं मूल्यविषये उल्लेखः अस्ति। योगविज्ञानं
अस्माकं पतञ्जलिविरचितं योगदर्शनं वर्तते, योगविज्ञानं तत्र स्पष्टरूपेण उल्लेखः अस्ति। अत्र किमपि सामान्यरूपेण उदाहरणं वर्तते, अहं स्पष्टरूपेण अधिकं न वच्मि समयाभावात्। अग्रे शान्ति, वास्तविकरूपेण शान्तिः नास्ति, गृहे शान्तिः नास्ति, समाजे शान्तिः नास्ति, देशे शान्तिः नास्ति। प्रकृतरूपेण शान्तिः कुत्र अस्ति? शान्तिः आभ्यन्तरे एव वर्तते। मनुष्यस्य आभ्यन्तरे मनसि एव शान्तिः आवश्यकी अस्ति, परन्तु जनाः बहिः एव अन्वेषणं कुर्वन्ति, अत्र शान्तिः नास्ति। शान्तिः तु बहिः न भवति, शान्तिः तु अन्ते एव भवति। अन्ते कथं शान्तिः भवितुमर्हति? तदर्थम् अस्माकं संस्कृतशास्त्रं वा संस्कृतभाषायां लिखितं यत् शास्त्रमस्ति तत्र प्राप्तुं शक्यते। अत्र यथा तन्मे मनः शिवसङ्कल्पमस्तु, भद्रं कर्णेभिः शृणुयाम देवा, तेन त्यक्तेन भुञ्जिता इति एवं रूपेण अस्माकं संस्कृतसाहित्ये शान्तिविषये लिखितमस्ति। गणितं शास्त्रम् आर्यभट्टप्रणीतम् इति अधुना पुस्तकेषु अपि अभवत्, पूर्वे परन्तु नासीत्, अधुना अभवत्। परन्तु भारतीयप्राचीनगणितम् अथवा वैदिकगणितं यदि कोऽपि जानाति, स्पष्टरूपेण अधिगच्छति, तर्हि गणितशास्त्रे सः बहु किमपि गभीरं कार्यं कर्तुं शक्नोति। तादृशरूपेण लिङ्क् वर्तते, वैज्ञानिकवत् एव तत्र किं सूत्राणाम् उल्लेखः अस्ति। अधुना यत् सूत्रमस्ति तद्वत् प्राचीने अपि आर्यभट्टीय ग्रन्थे एव लिखितं वर्तते। भौतिकविज्ञानम् अधुना किम् अस्ति तत्र रसार्णव, अगस्त्यसंहिता, बृहस्पतिसंहिता, न्यायदर्शन इत्यादिषु एव भौतिकविज्ञानविषये उल्लेखः अस्ति। सैन्यविज्ञानम् अधुना न, आधुनिकविषये न, सैन्यविज्ञानम् अस्माकं संस्कृतलिपिबद्धप्राचीनविषये एव। अस्माकं महाभारतं पश्यन्तु, तत्र अभिमन्योः चक्रव्यूहविषये भवतु, व्यूहरचनाविषये भवतु, सैन्यविज्ञानविषये तत्र उल्लेखः वर्तते, बहु उल्लेखः अस्ति। केवलं तेषां स्पष्टीकरणं ज्ञानमेव अस्माकं कृते नासीत्। यदि भारतीयज्ञानपरम्पराधारेण अध्ययनं भवति तर्हि स्पष्टीकरणमपि भवितुम् अर्हति। चिकित्साविज्ञानं, प्राणिविज्ञानं, प्राणिशास्त्रीयतत्त्वानि अपि वयं पश्यामः यत् संस्कृतसाहित्ये पर्याप्तानि वैज्ञानिकतत्त्वानि सन्ति। यथा अस्माकं पुरुषसूक्ते त्रयप्रकाराः प्राणिनः निर्देशिताः: चर्मपक्षिणः, वन्यपक्षिणः, प्राणिनः। चर्मपक्षिणः, वन्यप्राणिनः, ग्राम्यप्राणिनः। एवं रूपेण प्राणिनां विभागः वर्तते। ग्राम्यप्राणिनः अस्माकं समाजे तिष्ठन्ति, वन्यप्राणिनः वनप्रदेशे एव तिष्ठन्ति, चर्मपक्षिणः एव उड्डयनं कुर्वन्ति। केवलम् एवं न, वेदान्तदर्शने किञ्चित् भिन्नरूपेण अपि अस्ति। जरायुज, अण्डज, स्वेदज, उद्भिदज, एवं रूपेण अपि प्रकारभेदाः अस्माकं संस्कृतजगति वा संस्कृतसाहित्ये एव लिखितमस्ति। वास्तुशास्त्रं, शिल्पकला, अस्माकं प्राचीनं यदि ग्रन्थं पश्यामः, प्राचीनं मन्दिरं यदि पश्यामः, प्राचीनतां यदि तीर्थस्थानानां यदि अन्वेषणं कुर्मः, सर्वत्र एव वास्तुकलायाः, शिल्पकलायाः प्रदर्शनं प्राप्तुं शक्नुमः। तस्य आधारस्तम्भः भवति अस्माकं संस्कृतसाहित्यं। संस्कृतसाहित्ये एव एतस्मिन् विषये उल्लेखः अस्ति। किञ्चित् समाप्तिप्राय अस्माकं विषयः। अत्र आधुनिकविषयाः अपि अधुना वा सम्प्रति अध्ययनरताः एते विषयाः भवन्ति। संस्कृतभाषया एव आधुनिकविषयाः, यथा आयुर्वेद, योगविज्ञानं, सङ्गणकविज्ञानं, भाषाविज्ञानं, मनोविज्ञानं, कृषिः, अर्थशास्त्रं, वाणिज्यं, प्राकृतिकभाषा प्रसंस्करणं, वेदविज्ञानम्, अध्यात्मविज्ञानं, शिक्षाशास्त्रम्, इतिहासः, पर्यावरणं, पाण्डुलिपिविज्ञानं, प्राचीनभारतीयगणितं, संस्कृतपत्रकारिता, व्यावसायिकप्रबन्धनं, ग्रन्थालयविज्ञानं, अस्माकं क्षम्यताम्, अत्र ग्रन्थालयविज्ञानं भवति, लैब्ररी सैन्स्, शासकीयसेवा एवं शान्तिशिक्षा। एवं रूपेण अनेक आधुनिकविषयाः अस्माकं संस्कृतजगति संस्कृतभाषया एव अधुना अध्ययनरताः भवन्ति।
निष्कर्षरूपेण एवं केवलं वाक्यद्वयमेव वच्मि, सम्पूर्णसाहित्यं सम्पूर्णसंस्कृतसाहित्यं ज्ञाननिधिम् एव यच्छति। सर्वेपि विषयाः संस्कृतसाहित्ये सन्निहिताः सन्ति, लिपिबद्धाः सन्ति। केवलं चर्चा अभावात्, अध्ययन अभावात्, अनुशीलन अभावात्, अनुसंधान अभावात् एव ज्ञातुं न शक्नुवन्ति। अतः भारतीय ज्ञानपरम्परा आधारेण यदि तस्य अन्वेषणं भवति, संस्कृतभाषायां यद् लिखितमस्ति तस्य अन्वेषणं भवति, अवश्यमेव प्राचीनतां ज्ञातुं शक्नुमः, तस्य महत्त्वमपि ज्ञातुं शक्नुमः। अधिकं किमपि नास्ति। अहं केवलम् अन्तिमं वाक्यं वच्मि। ये केऽपि अस्माकं श्रुतवन्तः संस्कृते सर्वं मत्वा एकवारं तत्र अन्वेषणं वा अध्ययनं कर्तुं प्रयासरता भवन्तु। तेन अस्माकं समाजस्य, सभ्यतायाः, देशस्य प्रगतिः अवश्यमेव भवितुमर्हति। अधिकं न। धन्यवादः। बहुत बहुत धन्यवाद। बहुत सारगर्भित आज का व्याख्यान, बहुत अद्भुत, इतनी सुंदर प्रस्तुति कि आप पूरा संस्कृत वांग्मय जिसके कहते हैं, संस्कृत वांग्मय का संपूर्ण इतनी सरल भाषा में आज आपने प्रस्तुत किया है। शायद इस व्याख्यान को सुन करके जो संस्कृत प्रेमी हैं, जो संस्कृत को लगता है कि नहीं संस्कृत में कुछ नहीं है, संस्कृत एक मृद भाषा है, आज उनकी चक्षु खुल गया होगा कि क्या संस्कृत में क्या हो सकता है। हमारे नई शिक्षा नीति जो बनी है, हम संस्कृत में क्या क्या कर सकते हैं और किसमें हमें ध्यान देना है, आज इस व्याख्यान को सुन करके सभी की चक्षु खुल गई होगी। बहुत बहुत धन्यवाद सर, और आपने समय दिया और इसके लिए बहुत बहुत धन्यवाद। आपका संस्कृत हमेशा संस्कृत सौर्यम अनुसंधान संस्थान आपका भारी रहेगा। बहुत बहुत धन्यवाद। धन्यवाद।